अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। निर्दिष्टानि सुभाषितानि दिक्कालाद्यनवच्छिन्न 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 अनन्तचिन्मात्रमूर्तये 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 दिक्कालाद्यनवच्छिन्नानन्तचिन्मात्रमूर्तये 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 स्वानुभूत्येकमानाय स्वानुभूत्येकमानाय नमः शान्ताय तेजसे नमः शान्ताय तेजसे नमः शान्ताय तेजसे नमः शान्ताय तेजसे स्वानुभूत्येकमानाय नमः शान्ताय तेजसे स्वानुभूत्येकमानाय नमः शान्ताय तेजसे स्वानुभूत्येकमानाय नमः शान्ताय तेजसे स्वानुभूत्येकमानाय नमः शान्ताय तेजसे दिक्कालाद्यनवच्छिन्नानन्तचिन्मात्रमूर्तये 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 स्वानुभूत्येकमानाय नमः शान्ताय तेजसे यां चिन्तयामि सततं मयि सा विरक्ता यां चिन्तयामि सततं मयि सा विरक्ता यां चिन्तयामि सततं मयि सा विरक्ता साप्यन्यमिच्छति जनं स जनोऽन्यसक्तः साप्यन्यमिच्छति जनं स जनोऽन्यसक्तः साप्यन्यमिच्छति जनं स जनोऽन्यसक्तः साप्यन्यमिच्छति जनं स जनोऽन्यसक्तः यां चिन्तयामि सततं मयि सा विरक्ता साप्यन्यमिच्छति जनं स जनोऽन्यसक्तः यां चिन्तयामि सततं मयि सा विरक्ता साप्यन्यमिच्छति जनं स जनोऽन्यसक्तः यां चिन्तयामि सततं मयि सा विरक्ता साप्यन्यमिच्छति जनं स जनोऽन्यसक्तः यां चिन्तयामि सततं मयि सा विरक्ता साप्यन्यमिच्छति जनं स जनोऽन्यसक्तः अस्मत्कृते च परिशुष्यति काचिदन्या अस्मत्कृते च परिशुष्यति काचिदन्या अस्मत्कृते च परिशुष्यति काचिदन्या अस्मत्कृते च परिशुष्यति काचिदन्या
धिक्ताञ्च तञ्च मदनञ्च इमाञ्च माञ्च धिक्ताञ्च तं च मदनं च इमां च मां च धिक्तां च तं च मदनं च इमां च मां च धिक्ताञ्च तं च मदनं च इमां च मां च अस्मत्कृते च परिशुष्यति काचिदन्या धिक्ताञ्च तञ्च मदनञ्च इमाञ्च माञ्च अस्मत्कृते च परिशुष्यति काचिदन्या धिक्तां च तं च मदनं च इमां च मां च अस्मत्कृते च परिशुष्यति काचिदन्या धिक्तां च तं च मदनं च इमां च मां च अस्मत्कृते च परिशुष्यति काचिदन्या धिक्तां च तं च मदनं च इमां च मां च यां चिन्तयामि सततं मयि सा विरक्ता साप्यन्यमिच्छति जनं स जनोऽन्यसक्तः अस्मत्कृते च परिशुष्यति काचिदन्या धिक्ताञ्च तञ्च मदनञ्च इमाञ्च माञ्च यां चिन्तयामि सततं मयि सा विरक्ता साप्यन्यमिच्छति जनं स जनोऽन्यसक्तः अस्मत्कृते च परिशुष्यति काचिदन्या धिक्तां च तं च मदनं च इमां च मां च यां चिन्तयामि सततं मयि सा विरक्ता साप्यन्यमिच्छति जनं स जनोऽन्यसक्तः अस्मत्कृते च परिशुष्यति काचिदन्या धिक्तां च तं च मदनं च इमां च मां च अज्ञः सुखमाराध्यः सुखतरमाराध्यते विशेषज्ञः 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 ज्ञानलवदुर्विदग्धं ब्रह्मापि नरं न रञ्जयति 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 अज्ञः सुखमाराध्यः सुखतरमाराध्यते विशेषज्ञः ज्ञानलवदुर्विदग्धं ब्रह्मापि नरं न रञ्जयति अज्ञः सुखमाराध्यः सुखतरमाराध्यते विशेषज्ञः ज्ञानलवदुर्विदग्धं ब्रह्मापि नरं न रञ्जयति अज्ञः सुखमाराध्यः सुखतरमाराध्यते विशेषज्ञः ज्ञानलवदुर्विदग्धं ब्रह्मापि नरं न रञ्जयति अज्ञः सुखमाराध्यः सुखतरमाराध्यते विशेषज्ञः ज्ञानलवदुर्विदग्धं ब्रह्मापि नरं न रञ्जयति अज्ञः सुखमाराध्यः सुखतरमाराध्यते विशेषज्ञः ज्ञानलवदुर्विदग्धं ब्रह्मापि नरं न रञ्जयति प्रसह्यमणिमुद्धरेत् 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 मकरवक्त्रदंष्ट्राङ्कुरात् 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 मकरवक्त्रदंष्ट्राङ्कुरात्
मकरवक्त्रदंष्ट्राङ्कुरात् प्रसह्य मणिमुद्धरेत् प्रसह्य मणिमुद्धरेन्मकरवक्त्रदंष्ट्राङ्कुरात् प्रसह्य मणिमुद्धरेन्मकरवक्त्रदंष्ट्राङ्कुरात् प्रसह्य मणिमुद्धरेन्मकरवक्त्रदंष्ट्राङ्कुरात् प्रसह्य मणिमुद्धरेन्मकरवक्त्रदंष्ट्राङ्कुरात् समुद्रमपि सन्तरेत् समुद्रमपि सन्तरेत् समुद्रमपि सन्तरेत् समुद्रमपि सन्तरेत् प्रचलदूर्मिमालाकुलम् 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 प्रचरदूर्मिमालाकुलम् प्रचरदूर्मिमालाकुलम् प्रचलदूर्मिमालाकुलम् समुद्रमपि सन्तरेत् प्रचलदूर्मिमालाकुलम् समुद्रमपि संसरेत् सन्तरेत् समुद्रमपि सन्तरेत् प्रचलदूर्मिमालाकुलम् समुद्रमपि सन्तरेत् प्रचलदूर्मिमालाकुलम् समुद्रमपि सन्तरेत् प्रचलदूर्मिमालाकुलम् प्रसह्य मणिमुद्धरेन्मकरवक्त्रदंष्ट्राङ्कुरात् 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 समुद्रमपि सन्तरेत् प्रचलदूर्मिमालाकुलम् भुजङ्गमपि कोपितम् भुजङ्गमपि कोपितम् भुजङ्गमपि कोपितम् भुजङ्गमपि कोपितम् शिरसि पुष्पवद्धारयेत् शिरसि पुष्पवद्धारयेत् शिरसि पुष्पवद्धारयेत् शिरसि पुष्पवद्धारयेत् भुजङ्गमपि कोपितं शिरसि पुष्पवद्धारयेत् भुजङ्गमपि कोपितं शिरसि पुष्पवद्धारयेत् भुजङ्गमपि कोपितं शिरसि पुष्पवद्धारयेत् भुजङ्गमपि कोपितं शिरसि पुष्पवद्धारयेत् न तु प्रतिनिविष्ट न तु प्रतिनिविष्टमू न तु प्रतिनिविष्ट न तु प्रतिनिविष्ट न तु प्रतिनिविष्ट न तु प्रतिनिविष्ट मूर्खजनचित्तम् मूर्खजनचित्तं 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 मूर्खजनचित्तमाराधयेत् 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 न तु प्रतिनिविष्टमूर्खजनचित्तमाराधयेत् न तु प्रतिनिविष्ट मूर्खजनचित्तमाराधयेत् न तु प्रतिनिविष्ट मूर्खजनचित्तमाराधयेत् न तु प्रतिनिविष्ट प्रतिनिविष्ट நிறுத்தக்கூடாது न तु प्रतिनिविष्टमूर्खजन न तु प्रतिनिविष्ट मूर्खजनचित्तमाराधयेत् न तु प्रतिनिविष्ट मूर्खजनचित्तमाराधयेत् भुजङ्गमपि कोपितं शिरसि पुष्पवद्धारयेन्न तु प्रतिनिविष्ट मूर्खजनचित्तमाराधयेत् भुजङ्गमपि कोपितं शिरसि पुष्पवद्धारयेन्न तु प्रतिनिविष्ट मूर्खजनचित्तमाराधयेत्
भुजङ्गमपि कोऽपि तं शिरसि पुष्पवद्धारयेन्न तु प्रतिनिविष्टमूर्खजनचित्तमाराधयेत् भुजङ्गमपि कोऽपि तं शिरसि पुष्पवद्धारयेन्न तु प्रतिनिविष्टमूर्खजनचित्तमाराधयेत् प्रसह्यमणिमुद्धरेन्मकरवक्त्रदंष्ट्राङ्कुरात् समुद्रमपि सन्तरेत् प्रचलदूर्मिमालाकुलं भुजङ्गमपि कोऽपि तं शिरसि पुष्पवद्धारयेन्न तु प्रतिनिविष्टमूर्खजनचित्तमाराधयेत् प्रसह्यमणिमुद्धरेन्मकरवक्त्रदंष्ट्राङ्कुरात् समुद्रमपि सन्तरेत् प्रचलदूर्मिमालाकुलं भुजङ्गमपि कोऽपि तं शिरसि पुष्पवद्धारयेन्न तु प्रतिनिविष्टमूर्खजनचित्तमाराधयेत् प्रसह्यमणिमुद्धरेन्मकरवक्त्रदंष्ट्राङ्कुरात् समुद्रमपि सन्तरेत् प्रचलदूर्मिमालाकुलं भुजङ्गमपि कोऽपि तं शिरसि पुष्पवद्धारयेन्न तु प्रतिनिविष्टमूर्खजनचित्तमाराधयेत् प्रसह्यमणिमुद्धरेन्मकरवक्त्रदंष्ट्राङ्कुरात् समुद्रमपि सन्तरेत् प्रचलदूर्मिमालाकुलं भुजङ्गमपि कोऽपि तं शिरसि पुष्पवद्धारयेन्न तु प्रतिनिविष्टमूर्खजनचित्तमाराधयेत् लभेत सिकतासु तैलमपि यत्नतः पीडयन् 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 लभेत सिकता कितने सारा आ गया हरि वेंकटेश पिबेच्च मृगतृष्णिकासु सलिलं पिपासार्दितः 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 लभेत सिकतासु तैलमपि यत्नतः पीडयन् पिबेच्च मृगतृष्णिकासु सलिलं पिपासार्दितः लभेत सिकतासु तैलमपि यत्नतः पीडयन् पिबेच्च मृगतृष्णिकासु सलिलं पिपासार्दितः लभेत सिकतासु तैलमपि यत्नतः पीडयन् पिबेच्च मृगतृष्णिकासु सलिलं पिपासार्दितः लभेत सिकतासु तैलमपि यत्नतः पीडयन् पिबेच्च मृगतृष्णिकासु सलिलं पिपासार्दितः कदाचिदपि पर्यटन् शशविषाणमासादयेत्
शशविषाणमासादयेत् शशविषाणमासादयेत् न तु कदाचिदपि पर्यटन् शशविषाणमासादयेत् कदाचिदपि पर्यटन् शशविषाणमासादयेत् कदाचिदपि पर्यटन् शशविषाणमासादयेत् कदाचिदपि पर्यटन् शशविषाणमासादयेत् न तु प्रतिनिविष्टमूर्खजनचित्तमाराधयेत् न तु प्रतिनिविष्टमूर्खजनचित्तमाराधयेत् न तु प्रतिनिविष्टमूर्खजनचित्तमाराधयेत् न तु प्रतिनिविष्टमूर्खजनचित्तमाराधयेत् कदाचिदपि पर्यटन् शशविषाणमासादयेत् न तु प्रतिनिविष्टमूर्खजनचित्तमाराधयेत् कदाचिदपि पर्यटन् शशविषाणमासादयेत् न तु प्रतिनिविष्टमूर्खजनचित्तमाराधयेत् कदाचिदपि पर्यटन् शशविषाणमासादयेत् न तु प्रतिनिविष्टमूर्खजनचित्तमाराधयेत् लभेत सिकतासु तैलमपि यत्नतः पीडयन् पिबेच्च मृगतृष्णिकासु सलिलं पिपासार्दितः कदाचिदपि पर्यटन् शशविषाणमासादयेत् न तु प्रतिनिविष्टमूर्खजनचित्तमाराधयेत् लभेत सिकतासु तैलमपि यत्नतः पीडयन् पिबेच्च मृगतृष्णिकासु सलिलं पिपासार्दितः कदाचिदपि पर्यटन् शशविषाणमासादयेत् न तु प्रतिनिविष्टमूर्खजनचित्तमाराधयेत् लभेत सिकतासु तैलमपि यत्नतः पीडयन् पिबेच्च मृगतृष्णिकासु सलिलं पिपासार्दितः कदाचिदपि पर्यटन् शशविषाणमासादयेत् न तु प्रतिनिविष्टमूर्खजनचित्तमाराधयेत् व्यालं बालमृणाल तन्तुभिरसौ व्यालमृणाल तन्तुभिरसौ रोद्धुं समुजृम्भते वेरी गुड व्यालं बालमृणालतन्तुभिरसौ रोद्धुं समुजृम्भते व्यालं बालमृणालतन्तुभिरसौ रोद्धुं समुजृम्भते व्यालं बालमृणालतन्तुभिरसौ रोद्धुं समुजृम्भते व्यालं बालमृणालतन्तुभिरसौ रोद्धुं समुजृम्भते छेत्तुं वज्रमणिं छेत्तुं वज्रमणिं छेत्तुं वज्रमणिं छेत्तुं वज्रमणिं शिरीषकुसुमप्रान्तेन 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 सन्नह्यति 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 सन्नह्यति
छेत्तुं वज्रमणिं शिरीषकुसुमप्रान्तेन सन्नह्यति छेत्तुं वज्रमणिं शिरीषकुसुमप्रान्तेन सन्नह्यति छेत्तुं वज्रमणिं शिरीषकुसुमप्रान्तेन सन्नह्यति छेत्तुं वज्रमणिं शिरीषकुसुमप्रान्तेन सन्नह्यति व्यालं बालमृणालतं तु भिरसौ रोद्धुं समुजृम्भते छेत्तुं वज्रमणिं शिरीषकुसुमप्रान्तेन सन्नह्यति व्यालं बालमृणालतन्तुभिरसौ रोद्धुं समुजृम्भते छेत्तुं वज्रमणिं शिरीषकुसुमप्रान्तेन सन्नह्यति व्यालं बालमृणालतन्तुभिरसौ रोद्धुं समुजृम्भते छेत्तुं वज्रमणिं शिरीषकुसुमप्रान्तेन सन्नह्यति माधुर्यं मधुबिन्दुना रचयितुं माधुर्यं मधुबिन्दुना रचयितुं माधुर्यं मधुबिन्दुना रचयितुं माधुर्यं मधुबिन्दुना रचयितुं क्षाराम्बुधेरीहते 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 माधुर्यं मधुबिन्दुना रचयितुं क्षाराम्बुधेरीहते माधुर्यं मधुबिन्दुना रचयितुं क्षाराम्बुधेरीहते माधुर्यं मधुबिन्दुना रचयितुं क्षाराम्बुधेरीहते माधुर्यं मधुबिन्दुना रचयितुं क्षाराम्बुधेरीहते नेतुं वाञ्छति यः खलानपि नेतुं वाञ्छति यः खलानपि यः खलान्पथि नेतुं वाञ्छति यः खलान्पथि नेतुं वाञ्छति यः खलान्पथि सतां सूक्तैः सुधास्यन्दिभिः सतां सूक्तैः सुधास्यन्दिभिः सतां सूक्तैः सुधास्यन्दिभिः सतां सूक्तैः सुधास्यन्दिभिः नेतुं वाञ्छति यः खलानपि सतां खलान्पथि सतां सूक्तैः सुधास्यन्दिभिः नेतुं वाञ्छति यः खलान्पथि सतां सूक्तैः सुधास्यन्दिभिः नेतुं वाञ्छति यः खलान्पथि सतां सूक्तैः सुधास्यन्दिभिः नेतुं वाञ्छति यः खलान्पथि सतां सूक्तैः सुधास्यन्दिभिः माधुर्यं मधुबिन्दुना रचयितुं क्षाराम्बुधेरीहते नेतुं वाञ्छति यः खलान्पथि सतां सूक्तैः सुधास्यन्दिभिः माधुर्यं मधुबिन्दुना रचयितुं क्षाराम्बुधेरीहते नेतुं वाञ्छति यः खलान्पथि सतां सूक्तैः सुधास्यन्दिभिः माधुर्यं मधुबिन्दुना रचयितुं क्षाराम्बुधेरीहते नेतुं वाञ्छति यः खलान्पथि सतां सूक्तैः सुधास्यन्दिभिः माधुर्यं मधुबिन्दुना रचयितुं क्षाराम्बुधेरीहते नेतुं
नेतुं वाञ्छति यः खलान् पथि सतां सूक्तैः सुधास्यन्दिभिः व्यालं बालमृणालतं तुभिरसौ रोद्धुं समुजृम्भते छेत्तुं वज्रमणिं शिरीषकुसुमप्रान्तेन सन्नह्यति माधुर्यं मधुबिन्दुना रचयितुं क्षराम्बुधेरीहते नेतुं वाञ्छति यः खलान् पथि सतां सूक्तैः सुधास्यन्दिभिः व्यालं बालमृणालतन्तुभिरसौ रोद्धुं समुजृम्भते छेत्तुं वज्रमणिं शिरीषकुसुमप्रान्तेन सन्नह्यति माधुर्यं मधुबिन्दुना रचयितुं क्षाराम्बुधेरीहते नेतुं वाञ्छति यः खलान् पथि सतां सूक्तैः सुदास्यन्दिभिः व्यालं बालमृणालतन्तुभिरसौ रोद्धुं समुजृम्भते छेत्तुं वज्रमणिं शिरीषकुसुमप्रान्तेन सन्नह्यति माधुर्यं मधुबिन्दुना रचयितुं क्षाराम्बुधेरीहते नेतुं वाञ्छति यः खलान् पथि सतां सूक्तैः सुधास्यन्दिभिः स्वायत्तमेकान्तगुणं विधात्रा स्वायत्तमेकान्तगुणं विधात्रा स्वायत्तमेकान्तगुणं विधात्रा स्वायत्तमेकान्तगुणं विधात्रा विनिर्मितं छादनमज्ञतायाः विनिर्मितं साधनमज्ञतायाः विनिर्मितं साधनमज्ञतायाः विनिर्मितं साधनमज्ञतायाः स्वायत्तमेकान्तगुणं विधात्रा विनिर्मितं छादनमज्ञतायाः स्वायत्तमेकान्तगुणं विधात्रा विनिर्मितं साधनमज्ञतायाः स्वायत्तमेकान्तगुणं विधात्रा विनिर्मितं साधनमज्ञतायाः स्वायत्तमेकान्तगुणं विधात्रा विनिर्मितं साधनमज्ञतायाः विशेषतः सर्वविदां समाजे विशेषतः सर्वविदां समाजे विशेषतः सर्वविदां समाजे विशेषतः सर्वविदां समाजे विभूषणं मौनमपण्डितानां विभूषणं मौनमपण्डितानां विभूषणं मौनमपण्डितानां विभूषणं मौनमपण्डितानां विशेषतः सर्वविदां समाजे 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 विभूषणं मौनमपण्डितानां स्वायत्तमेकान्तगुणं विधात्रा विनिर्मितं छादनमज्ञतायाः विशेषतः सर्वविदां समाजे विभूषणं मौनमपण्डितानां स्वायत्तमेकान्तगुणं विधात्रा विनिर्मितं साधनमज्ञतायाः
विशेषतः सर्वविदां समाजे विभूषणं मौनमपण्डितानां स्वायत्तमेकान्तगुणं विधात्रा विनिर्मितं साधनमज्ञतायाः विशेषतः सर्वविदां समाजे विभूषणं मौनमपण्डितानाम् यदा किञ्चिज्ञोऽहम् यदा किञ्चिज्ञोऽहं यदा किञ्चिज्ञोऽहं यदा किञ्चिज्ञोऽहं गज इव मदान्धः समभवम् गज इव मदान्धः समभवम् गज इव मदान्धः समभवम् गज इव मदान्धः समभवम् यदा किञ्चिज्ञोऽहं मद इव गज इव मदान्धः समभवम् यदा किञ्चिज्ञोऽहं गज इव मदान्धः समभवम् यदा किञ्चिज्ञोऽहं गज इव मदान्धः समभवम् यदा किञ्चिज्ञोऽहं गज इव मदान्धः समभवम् तदा सर्वज्ञोऽस्मीति तदा सर्वज्ञोऽस्मीति तदा सर्वज्ञोऽस्मीति तदा सर्वज्ञोऽस्मीति अभवदवलिप्तं मम मनः अभवदवलिप्तं मम मनः अभवदवलिप्तं मम मनः अभवदवलिप्तं मम मनः तदा सर्वज्ञोऽस्मीत्यभवदवलिप्तं मम मनः तदा सर्वज्ञोऽस्मीत्यभवदवलिप्तं मम मनः तदा सर्वज्ञोऽस्मीत्यभवदवलिप्तमभवः मम मनः तदा सर्वज्ञोऽस्मीत्यभवदवलिप्तं मम मनः मनः यदा किञ्चिज्ञोऽहं गज इव मदान्धः समभवम् तदा सर्वज्ञोऽस्मीत्यभवदवलिप्तं मम मनः यदा किञ्चिज्ञोऽहं गज इव मदान्धः समभवम् तदा सर्वज्ञोऽस्मीत्यभवदवलिप्तं मम मनः यदा किञ्चिज्ञोऽहं गज इव मदान्धः समभवम् तदा सर्वज्ञोऽस्मीत्यभवदवलिप्तं मम मनः यदा किञ्चिज्ञोऽहं गज इव मदान्धः समभवम् तदा सर्वज्ञोऽस्मीत्यभवदवलिप्तं मम मनः यदा किञ्चित् बुधजन यदा किञ्चित् बुधजन यदा किञ्चित् बुधजन यदा किञ्चित् बुधजन यदा किञ्चित् बुधजनसकाशादवगतम् यदा किञ्चित् बुधजनसकाशादवगतम् यदा किञ्चित् बुधजनसकाशादवगतम् यदा किञ्चित् बुधजनसकाशादवगतम् तदा मूर्खोऽस्मीति तदा मूर्खोऽस्मीति तदा मूर्खोऽस्मीति तदा मूर्खोऽस्मीति ज्वर इव मदो मे व्यपगतः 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 तदा मूर्खोऽस्मीति ज्वर इव मदो मे व्यपगतः तदा मूर्खोऽस्मीति ज्वर इव मदो मे व्यपगतः तदा मूर्खोऽस्मीति ज्वर इव
मदो मे व्यपगतः तदा मूर्खोऽस्मीति ज्वर इव मदो मे व्यपगतः तदा मूर्खोऽस्मीति ज्वर इव मदो मे व्यपगतः यदा किञ्चित् किञ्चित् बुधजनसकाशादवगतं तदा मूर्खोऽस्मीति ज्वर इव मदो मे व्यपगतः यदा किञ्चित् किञ्चित् बुधजनसकाशादवगतं तदा मूर्खोऽस्मीति ज्वर इव मदो मे व्यपगतः यदा किञ्चित् किञ्चित् बुधजनसकाशादवगतं तदा मूर्खोऽस्मीति ज्वर इव मदो मे व्यपगतः यदा किञ्चित् किञ्चित् बुधजनसकाशादवगतं तदा मूर्खोऽस्मीति ज्वर इव मदो मे व्यपगतः यदा किञ्चिज्ञोऽहं गज इव मदान्धः समभवम् तदा सर्वज्ञोऽस्मीत्यभवदवलिप्तं मम मनः यदा किञ्चित् किञ्चित् बुधजनसकाशादवगतं तदा मूर्खोऽस्मीति ज्वर इव मदो मे व्यपगतः यदा किञ्चित् ज्ञोऽहं गज इव मदान्धः समभवम् तदा सर्वज्ञोऽस्मीत्यभवदवलिप्तं मम मनः यदा किञ्चित् किञ्चित् बुधजनसकाशादवगतं तदा मूर्खोऽस्मीति ज्वर इव मदो मे व्यपगतः यदा किञ्चित् ज्ञोऽहं गज इव मदान्धः समभवम् तदा सर्वज्ञोऽस्मीत्यभवदवलिप्तं मम मनः यदा किञ्चित् किञ्चित् बुधजनसकाशादवगतं तदा मूर्खोऽस्मीति ज्वर इव मदो मे व्यपगतः यदा किञ्चित् ज्ञोऽहं गज इव मदान्धः समभवम् तदा सर्वज्ञोऽस्मीत्यभवदवलिप्तं मम मनः यदा किञ्चित् किञ्चित् बुधजनसकाशादवगतं तदा मूर्खोऽस्मीति ज्वर इव मदो मे व्यपगतः कृमिकुलचितं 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 लालाक्लिन्नं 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 कृमिकुलचितं लालाक्लिन्नं कृमिकुलचितं लालाक्लिन्नं कृमिकुलचितं लालाक्लिन्नं कृमिकुलचितं लालाक्लिन्नं विगन्धिजुगुप्सितं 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 कृमिकुलचितं लालाक्लिन्नं विगन्धिजुगुप्सितं कृमिकुलचितं लालाक्लिन्नं विगन्धिजुगुप्सितं कृमिकुलचितं लालाक्लिन्नं विगन्धिजुगुप्सितं कृमिकुलचितं लालाक्लिन्नं विगन्धिजुगुप्सितं निरुपमरसं प्रीत्या खादन् निरुपमरसं प्रीत्या खादन् निरुपमरसं प्रीत्या खादन् निरुपमरसं प्रीत्या खादन् खादन् खादन्नरास्थिनिरामिषम् खादन्नरास्थिनिरामिषं खादन्नरास्थिनिरामिषं खादन्निरास्थिनिरामिषं नरास्थिनिरामिषं निरुपमरसं प्रीत्या खादन्नरास्थिनिरामिषम्
लालाक्लिन्नविगन्धिजुगुप्सितं निरुपमरसं प्रीत्या खादन्नरास्थिनिरामिषम् निरुपमरसं प्रीत्या खादन्नरास्थिनिरामिषम् निरुपमरसं प्रीत्या खादन्नरास्थिनिरामिषम् कृमिकुलचितं लालाक्लिन्नं विगन्धिसुजुगुप्सितं निरुपमरसं प्रीत्या खादन्नरास्थिनिरामिषम् कृमिकुलचितं लालाक्लिन्नं विगन्धिजुगुप्सितं निरुपमरसं प्रीत्या खादन्नरास्थिनिरामिषम् कृमिकुलचितं लालाक्लिन्नं विगन्धिजुगुप्सितं निरुपमरसं प्रीत्या खादन्नरास्थिनिरामिषम् कृमिकुलचितं लालाक्लिन्नं विगन्धिजुगुप्सितं निरुपमरसं प्रीत्या खादन्नरास्थिनिरामिषम् सुरपतिमपि सुरपितमपि सुरपतिमपि सुरपतिमपि श्वापार्श्वस्थं सुरपतिमपि श्वापार्श्वस्थं सुरपतिमपि श्वापार्श्वस्थं सुरपतिमपि श्वापार्श्वस्थं विलोक्य न शङ्कते विलोक्य न शङ्कते विलोक्य न शङ्कते विलोक्य न शङ्कते सुरपतिमपि श्वापार्श्वस्थं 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 विलोक्य न शङ्कते न हि गणयति क्षुद्रो जन्तुः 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 परिग्रहफल्गुताम् परिग्रहफल्गुताम् सुरपति न हि गणयति क्षुद्रो जन्तुः परिग्रहफल्गुताम् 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 सुरपतिमपि श्वापार्श्वस्थं विलोक्य न शङ्कते न हि गणयति क्षुद्रो जन्तुः परिग्रहफल्गुताम् सुरपतिमपि श्वापार्श्वस्थं विलोक्य न शङ्कते न हि गणयति क्षुद्रो जन्तुः परिग्रहफल्गुताम् सुरपतिमपि श्वापार्श्वस्थं विलोक्य न शङ्कते न हि गणयति क्षुद्रो जन्तुः परिग्रहफल्गुताम् सुरपतिमपि श्वापार्श्वस्थं विलोक्य न शङ्कते न हि गणयति क्षुद्रो जन्तुः परिग्रहफल्गुताम् कृमिकुलचितं लाला அந்த இதில் நீதி சதகத்தில் ஸ்லோகம் कृमिकुलचितं लालाक्लिन्नं विगन्धिजुगुप्सितं निरुपमरसं प्रीत्या खादन्नरास्थिनिरामिषम् सुरपतिमपि श्वापार्श्वस्थं विलोक्य न शङ्कते न हि गणयति क्षुद्रो जन्तुः परिग्रहफल्गुताम् कृमिकुलचितं लालाक्लिन्नं विगन्धिजुगुप्सितं
निरुपमरसं प्रीत्या खादन्नरास्थिनिरामिषम् सुरपतिमपि श्वापाश्वस्थं विलोक्य न शङ्कते न हि गणयति क्षुद्रो जन्तुः परिग्रहफल्गुताम् कृमिकुलजितं लालाक्लिन्नं विगन्धिजुगुप्सितं निरुपमरसं प्रीत्या खादन्नरास्थिनिरामिषम् सुरपतिमपि श्वापार्श्वस्थं विलोक्य न शङ्कते न हि गणयति क्षुद्रो जन्तुः परिग्रहफल्गुताम् शिरश्चार्वं स्वर्गात् शिरश्चार्वं स्वर्गात् शिरश्चार्वं स्वर्गात् शिरश्चार्वं स्वर्गात् पशुपतिशिरस्तः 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 क्षितिधरम् क्षितिधरं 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 पशुपतिशिरस्तः क्षितिधरम् पशुपतिशिरस्तः शिरस्तः क्षितिधरं पशुपतिशिरस्तः क्षितिधरं पशुपतिशिरस्तः क्षितिधरम् शिरश्चार्वं स्वर्गात् पशुपतिशिरस्तः क्षितिधरम् शिरश्चार्वं स्वर्गात् पशुपतिशिरस्तः क्षितिधरम् शिरश्चार्वं स्वर्गात् पशुपतिशिरस्तः क्षितिधरम् शिरश्चार्वं स्वर्गात् पशुपतिशिरस्तः क्षितिधरम् महीध्रादुत्तुङ्गात् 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 अवनिमवनेश्चापि जलधिम् अवनिमवनेश्चापि जलधिम् अवनिमवनेश्चलपि अवनिमवनेश्चापि अवनिमवनेश्चापि जलधिम् अवनिमवनेश्चापि जलधिम् अवनिमवनेश्चापि जलधिम् महीध्रादुत्तुङ्गादवनिमवनेश्चापि जलधिम् महीध्रादुत्तुङ्गादवनिमवनेश्चापि जलधिम् महीध्रादुत्तुङ्गादवनिमवनेश्चापि जलधिम् महीध्रादुत्तुङ्गाद् अवनिमवनेश्चापि जलधिम् महीध्रादुत्तुङ्गाद् अवनिमवनेश्चापि जलधिम् शिरश्चार्वं स्वर्गात् पशुपतिशिरस्तः क्षितिधरम् महीध्रादुत्तुङ्गादवनिमवनेश्चापि जलधिम् शिरश्चार्वं स्वर्गात् पशुपतिशिरस्तः क्षितिधरम् महीध्रादुत्तुङ्गादवनिमवनेश्चापि जलधिम् शिरश्चार्वं स्वर्गात् पशुपतिशिरस्तः क्षितिधरम् महीध्रादुत्तुङ्गात् अवनिमवनेश्चापि जलधिम् शिरश्चार्वं स्वर्गात् पशुपतिशिरस्तः क्षितिधरम् पशुपतिशिरस्तः क्षितिधरम् महीध्रादुत्तुङ्गादवनिमवनेश्चापि जलधिम् अधोधो गङ्गेयं पदमुपगता अधोधो गङ्गेयं पदमुपगता अधोधो गङ्गेयं पदमुपगता
अधोऽधो गङ्गेयं पदमुपगता अधोऽधो गङ्गेयं पदमुपगता अधोऽधो गङ्गेयं पदमुपगतास्तोकमथवा अधोऽधो गङ्गेयं पदमुपगतास्तोकमथवा अधोऽधो गङ्गेयं पदमुपगतास्तोकमथवा अधोऽधो गङ्गेयं पदमुपगतास्तोकमथवा विवेकभ्रष्टानां भवति विनिपातः शतमुखः विवेकभ्रष्टानां भवति विनिपातः शतमुखः विवेकभ्रष्टानां भवति विनिपातः शतमुखः विवेकभ्रष्टानां भवति विनिपातः शतमुखः अधोऽधो गङ्गेयं पदमुपगतास्तोकमथवा विवेकभ्रष्टानां भवति विनिपातः शतमुखः अधोऽधो गङ्गेयं पदमुपगतास्तोकमथवा विवेकभ्रष्टानां भवति विनिपातः शतमुखः अधोऽधो गङ्गेयं पदमुपगतास्तोकमथवा विवेकभ्रष्टानां भवति विनिपातः शतमुखः शिरश्चार्वं स्वर्गात् पशुपतिशिरस्तः क्षितिधरम् अवनिमवनेश्चापि जलधिम् अधोऽधो गङ्गेयं पदमुपगतास्तोकमथवा विवेकभ्रष्टानां भवति विनिपातः शतमुखः शिरश्चार्वं स्वर्गात् पशुपतिशिरस्तः क्षितिधरम् अवनिमवनेश्चापि जलधिम् अधोऽधो गङ्गेयं पदमुपगतास्तोकमथवा विवेकभ्रष्टानां भवति विनिपातः शतमुखः शिरश्चार्वं स्वर्गात् पशुपतिशिरस्तः क्षितिधरम् महीध्रादुत्तुङ्गादवनिमवनेश्चापि जलधिम् अधोऽधो गङ्गेयं पदमुपगतास्तोकमथवा विवेकभ्रष्टानां भवति विनिपातः शतमुखः शिरश्चार्वं स्वर्गात् पशुपतिशिरस्तः क्षितिधरम् महीध्रादुत्तुङ्गादवनिमवनेश्चापि जलधिम् अधोऽधो गङ्गेयं पदमुपगतास्तोकमथवा विवेकभ्रष्टानां भवति विनिपातः शतमुखः श्रीमते रामानुजाय